श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं एकत्रिंशः सर्गः। रामोक्त्या सुग्रीवे कोपे कोपं मन्वानो लक्ष्मणः सुग्रीववदे उद्यतोऽभूत्। तं सान्त्वयन् रामः सुग्रीवे साम्नैव व्यवहर्तुं लक्ष्मणं प्रेषयति। साम्नैव व्यवहर्तुं लक्ष्मणं प्रेषयति। नाटितकोपाटोपः शरचापपाणिलक्ष्मणः किष्किन्धामेत्य स्वागमनं सुग्रीवाय निवेदयितुम् अङ्गदं प्रेषयति। प्रविश्याङ्गदेन कथितलक्ष्मणागमनोऽपि सुग्रीवो मदवशातया न तच्चाग्राहापि तु वित्रस्तक कपिकुल कपिकुल किलकिला रवेणोत् बुद्धो मन्त्रिवराभ्यां च वेदित लक्ष्मणागमनस्थं प्रसादयितुम् अप्रार्थि। सकामितं दीनमदीनसत्त्वं शोकाभिपत्नं समुदीर्णकामं नरेन्द्रसूनुर्नरदेवपुत्रं रामानुजः पूर्वजमित्युवाच। न वानरस्थास्यति साधुवृत्ते न मन्यते कर्मफलानुषङ्गान्। न भोक्ष्यते वानरराज्यलक्ष्मीं तथा हि नातिक्रमते स्य बुद्धिः। मतिक्षयाद्राम्य राम्य सुखेषु सत्कस्तव प्रसादात् प्रतिकार बुद्धिः। हतोग्रजं पश्यतु वीरवालिनं न राज्यमेवं विगुणस्य देयम्। न धारये कोपमदीर्णवं वेगं निहन्ति सुग्रीवमसत्यमद्य। हरिप्रवीरैः सह वालिपुत्रो नरेन्द्रपुत्र्या विचयं करोतु। तथा तद्भानसनमुत्पतन्तं निवेदितार्थं रणचण्डकोपम् उवाच रामः परवीरहन्ता स्ववीक्षितं सानुनयं च वाक्यम्। नहि वै त्वद्विदो लोके पापमेवं समाचरेत् कोपमार्येण यो हन्ति स वीरः पुरुषोत्तमः। नेदमत्र त्वया ग्राह्यं साधुवृत्तेन लक्ष्मण तां प्रीतिमनुवर्तस्व पूर्ववृत्तं च सङ्गतं। सामोपहितया वाचा रूक्षाणि परिवर्जयन् वक्तुमर्हसि सुग्रीवं व्यतीतं कालपर्यते कालपर्यये सोग्रजेनानुशिष्टार्थे यतावत् पुरुषशभः प्रविवेशपुरीं वीरो लक्ष्मणः परवीरः। तत शुभमति प्राज्ञो भ्रातुप्रियहिते व्रतः लक्ष्मणः प्रतिसंवृद्धो जगाम भवनं कपेः। शक्रबाणासनप्रख्यं धनुकालान्तकोपमम् प्रहृष्य गिरिशृङ्गाभं मन्दरसानुमानिव यथोक्तकारी वचनम् उत्तरं चैव सोत्तरं। बृहस्पतिसमो बुद्ध्या मत्वा रामानुजस्तदा कामक्रोधसमुत्तेन भ्रातुक्रोधाग्निनावृतः। प्रभञ्जन इव प्रीतः प्रययौ लक्ष्मणस्ततः। सालतालाश्वकर्णाश तरसा पातयन् बलान् पर्यस्यग्निर्यग्गिरिकूटानि द्रुमानन्याश्च वेगितः। शिलाशशाकली कुर्वन् पद्भ्यां गज द इवाक्षुगः। धरमेकपदं त्यक्त्वा ययौ कार्यवशात् द्रुतम् तामपश्यद् बलाकीर्णां हरिराजमहापुरीं। दुर्गामीक्ष्वाकुशार्दूलः किष्किन्धां गिरिसङ्कटे रोषात् प्रस्फुरमाणोष्टः सुग्रीवं प्रति लक्ष्मणः। ददर्श नानरान् भीमान् किष्किन्धायां बहिश्चरान् तं दृष्ट्वा वानराः सर्वे लक्ष्मणं पुरुषशभं शैलशृङ्गानि शत
दशः प्रवृद्धाश्रमहीरुहान् जगृहुः कुञ्चर प्रख्या वानरा पर्वतांतरे तान् गृहीत प्रहररान् सर्वान् दृष्ट्वा तु लक्ष्मणः बभूव द्विगुणं क्रुद्धो बह्विन्धनैवानलः तं ते भयपरीताङ्गः क्षुब्धं दृष्ट्वा प्लवङ्गमाः कालमृत्युयुगान्ताभं युगान्ताभं शतशो विद्रुताधीशः तत सुग्रीव भवनं प्रविश्य हरिपुङ्गवाः क्रोधमागमनं चैव लक्ष्मणस्य न्यवेदयन् तारया सहित कामी सक्त कपिवृष्टस्तदा न तेषां कपिसिंहानां शुश्राव वचनं तदा तत सचिव सन्दिष्टा हरयोरो महर्षणाः गिरिकुञ्जर मेघाबा नगर नगरान्निर्ययुस्तदा नकदंश्रायुधा सर्वे वीरा विकृतदर्शनाः सर्वे शार्दूलदंश्राश्च सर्वे विवृतदर्शनाः दर्शनाग बलाः केचित् केचिदृश गुणोत्तराः दशगुणोत्तराः केचिन्नागसहस्रस्य बभूवुस्तुल्यवर्चयः ततस्तैकपिभिर्वा व्याप्तां द्रुमहस्तैर्महाबलैः अपश्यल्लक्ष्मणक्रुद्धः किष्किन्धां तां दुरासदां ततस्ते हरयः सर्वे प्राकारपरिकान्तरात् निष्क्रम्योदर ग्रसत्वात्सु वास्तु तस्तुराविष्कृतं तदा सुग्रीवस्य प्रमादं च पूर्वजस्यार्भमात्मवान् दृष्ट्वा क्रोधवशं वीरः पुनरेव जगाम सः सदीर्घोष्णमहोच्छ्वासः कोपसंरक्तलोचनः बभूव नरशार्दूलः सधूमैव पावकः बाणशल्पस्फुरस् जिह्वः सायकासन भोगवान् त्वतेजो विषय विषसम्भूतः पञ्चास्य इव पन्नगाः पन्नगः तं दीप्तामिव कालाग्निं नागेन्द्रामिव कोपितं समासाद्याङ्गदस्त्रासात् विषादमग मत्परम् सोद्गतं रोषमान् रोषतां राक्षः सन्धिदेश महायशाः सुग्रीवः कथ्यतां वत्स ममागमनमित्युत एष रामानुज प्राप्तस् वत्सकाशमरिन्दम भ्रातुर्व्यसन संतप्तो द्वारि तिष्ठति लक्ष्मणः तस्य वाक्यं यदि रुचिः क्रियतां साधु वानरः इत्युक्त्वा शीघ्रमागच्छ वत्सवाक्यमरिन्दम लक्ष्मणस्य वच श्रुत्वा शोकाविष्टो अङ्गदो ब्रवीत् पितुः समीपमागम्य सौमित्रीरयमागतः अताङ्गदस्तस्य सुतीव्रवाचा सम्भ्रान्तभावः परदीनवक्त्रः निर्गत्य पूर्वं नृपतेस्तरस्वी ततो अरुमाया शरणौ ववन्दे सङ्गृह्य पादौ निपुरुः व्रतेजा जग्राह मातुः पुनरेव पादौ पादौरुमायाश्च निपीडयित्वा निवेदयामास ततस्तदर्थं न निद्राकुलान्तसवीतो वानरो न विकुन्दवान् बभूव विबुद्धवान् बभूव मदमत्तश्च मदनेन च मोहितः ततः किल किलां चक्रुर्लक्ष्मणं प्रेक्ष्य वानराः प्रसादयन्तस्तं क्रुद्धं भयमोहितचेतसः ते महैगणित
दृष्ट्वा वज्रशनि सममस्वनं सिंहनादं समं चक्रुर्लक्ष्मणस्य समीपतः तेन शब्देन महता प्रत्यबुध्यत वानरः प्रदवे विह्वलतां राक्षो व्याकुलस्तु स्रग्विभूषणः अताङ्गतवच श्रुत्वा तेनैव च समागतौ मन्त्रिणौ वानरेन्द्रस्य सम्मतो दारदर्शनौ प्लक्षश्चैव प्रभावश्च मन्त्रिणावर्थधर्मयोः वक्तुमुच्छावचं प्राप्तं लक्ष्मणं तौ शशंसस्तुः प्रसादयित्वा सुग्रीवं वचनैः सार्थनिश्चितैः आसीनं पर्युपासीनौ यथाशक्रं मरुत्पतिं सत्यसन्धौ महाभागौ भ्रातरौ रामलक्ष्मणौ मनुष्यभावं सम्प्राप्तौ राज्यार्हौ राजदायिनौ तयोरेको धनुष्पाणिर्द्वारि तिष्ठति लक्ष्मणः यस्य भीता प्रवेपन्तो नादान् मुञ्चति वानराः स एष राघवः प्राता लक्ष्मणो वाक्यसारथिः व्यवसाय रतः प्राप्तस्तस्य रामस्य शासनात् अयं च तनयो राजन् ताराय दयितोऽङ्गदः लक्ष्मणेन सकाशं ते प्रेषितस्त्वरया नघ सोऽयं रोषपरी ताक्षो द्वारि तिष्ठति वीर्यवान् वानरान् वानरपते चक्षुषा निर्दहान्निव तस्य मूर्ध्ना प्रणामं त्वं सपुत्रः सह बान्धवः गच्छ शीघ्रं महाराज रोषो ह्यद्योपशाम्यताम् यता हि रामो धर्मात्मा तत्कुरुष्व समाहितः राजन्स्तिष्ठ स्वसमये भव सत्यप्रतिश्रवः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे एकत्रिंशः सर्गः।